नमो नमः। नमो नमः। अद्य बुधवासरः। अद्य बुधवासरः। श्वः गुरुवासरः। श्वः गुरुवासरः। अद्य कः वासरः? अद्य बुधवासरः। पुनः वदतु। अद्य बुधवासरः। बुधवासरः कदा? भवती वदतु। बुधवासरः अद्य। अद्य समीचीनम्। श्वः कः वासरः? भवान् वदतु। श्वः गुरुवासरः। श्वः गुरुवासरः। श्वः गुरुवासरः। वदतु पुनः। वदतु। श्वः गुरुवासरः। गुरुवासरः कदा? श्वः। श्वः गुरुवासरः। श्वः गुरुवासरः। परश्वः शुक्रवासरः। परश्वः शुक्रवासरः। शुक्रवासरः कदा? भवती वदतु। परश्वः शुक्रवासरः। समीचीनम्। परश्वः कः वासरः? भवान् वदतु। परश्वः शुक्रवासरः। शुक्रवासरः कदा? भवान् वदतु। परश्वः शुक्रवासरः। समीचीनम्। अद्य बुधवासरः। ह्यः मंगलवासरः। ह्यः मंगलवासरः। मंगलवासरः कदा? ह्यः मंगलवासरः। वदतु पुनः। वदतु। ह्यः मंगलवासरः। ह्यः मंगलवासरः। ह्यः मंगलवासरः। परह्यः सोमवासरः। परह्यः सोमवासरः। भवान् वदतु। परह्यः कः वासरः? परह्यः सोमवासरः। सोमवासरः कदा? भवती वदतु। सोमवासरः परह्यः। समीचीनम्। इदानीम् एवमेव अभ्यासं कुर्मः। अद्य भानुवासरः इति चिन्तयन्तु। अद्य भानुवासरः इति चिन्तयन्तु। अहं प्रश्नं पृच्छामि, वदन्तु। अद्य भानुवासरः। भवती वदतु। भानुवासरः कदा? अद्य भानुवासरः। सोमवासरः कदा? भवती वदतु। श्वः सोमवासरः। समीचीनम्। मङ्गलवासरः कदा? भवान् वदतु। परश्वः मङ्गलवासरः। समीचीनम्। अद्य कः वासरः? अद्य भानुवासरः। शनिवासरः कदा? प्रकाशः वदतु। शनिवासरः कदा? ह्यः शनिवासरः। शुक्रवासरः कदा? भवती वदतु। समीचीनम्। इदानीं भवन्तः वदन्तु। अद्य मास्तु, केवलम् अद्य, श्वः, परश्वः एवम् अभ्यासं कुर्वन्तु। अद्य बुधवासरः। अद्य बुधवासरः। श्वः गुरुवासरः। गुरुवासरः कदा? श्वः गुरुवासरः। शुक्रवासरः कदा? परश्वः शुक्रवासरः। उत्तमम्। परश्वः शुक्रवासरः। प्रपरश्वः शनिवासरः। प्रपरश्वः शनिवासरः। शनिवासरः कदा? परपरश्वः शनिवासरः। पुनः वदन्तु। उत्तमम्। ह्यः मङ्गलवासरः। ह्यः मङ्गलवासरः। मङ्गलवासरः कदा? ह्यः मङ्गलवासरः। सोमवासरः कदा? परह्यः सोमवासरः। समीचीनम्। परह्यः सोमवासरः। प्रपरह्यः धानुवासरः। प्रपरह्यः धानुवासरः। भानुवासरः कदा? पुनः वदन्तु। समीचीनम्। इदानीं पुनः एकम् अभ्यासं कुर्मः। ह्यः शुक्रवासरः इति चिन्तयन्तु। ह्यः शुक्रवासरः इति चिन्तयन्तु। अहं प्रश्नं पृच्छामि, उत्तरं वदन्तु। शनिवासरः कदा? ह्यः शुक्रवासरः। शनिवासरः कदा? अद्य शनिवासरः। समीचीनम्। शनिवासरः कदा? अद्य शनिवासरः। भानुवासरः कदा?
उत्तमम्। सोमवासरः कदा? मंगलवासरः कदा? उत्तमम्। पुनः चिन्तयन्तु, ह्यः शुक्रवासरः, गुरुवासरः कदा? बुधवासरः कदा? मंगलवासरः कदा? प्रपरह्यः, प्रपरह्यः वदतु, पुनः वदन्तु। अद्य, श्वः, परश्वः, प्रपरश्वः। अद्य, ह्यः, परह्यः, प्रपरह्यः। भानुवासरः, सोमवासरः, मंगलवासरः, बुधवासरः, गुरुवासरः, शुक्रवासरः, शनिवासरः। इदानीं कः समयः? पञ्चवादनम्। समीचीनम्। कः समयः? षड्वादनम्। इदानीं कः समयः? द्वादशवादनम्। कः समयः वदतु? एकवादनम्। उत्तमम्। कः समयः? द्विवादनम्। उत्तमम्। कः समयः? त्रिवादनम्। साधु, समीचीनम्। इदानीं कः समयः? चतुर्वादनम्। समीचीनम्। इदानीं कः समयः वदतु? सपादपञ्चवादनम्। सपादपञ्चवादनम्। इदानीं पादोनचतुर्वादनम्। इदानीं कः समयः वदतु? पञ्च अधिक षड्वादनम्। पञ्च अधिक षड्वादनम्। पुनः वदन्तु। पञ्च अधिक षड्वादनम्। समीचीनम्। इदानीं कथयन्तु। दश अधिक षड्वादनम्। समीचीनम्। इदानीं वदन्तु। विंशति अधिक षड्वादनम्। पुनः वदन्तु। विंशति अधिक षड्वादनम्। विंशति अधिक षड्वादनम्। इदानीं वदन्तु। पञ्चविंशति अधिक षड्वादनम्। पञ्चविंशति अधिक षड्वादनम्। वदन्तु। पञ्चविंशति अधिक षड्वादनम्। इदानीं पञ्च ऊन सप्तवादनम्। पञ्च ऊन सप्तवादनम्। इदानीं कः समयः? दश ऊन सप्तवादनम्। इदानीं कः समयः? पादोन सप्तवादनम्। समीचीनम्। उत्तमम्। वयं प्रातःकाले मिलामः चेत् किं वदामः? सुप्रभातम्। किं वदामः? सुप्रभातम्। पुनः वदन्तु। सुप्रभातम्। रात्रौ किं वदामः? शुभरात्रिः। किं वदामः? शुभरात्रिः। पुनः वदन्तु। शुभरात्रिः। अन्यसमये मिलन्ति चेत् किं वदामः? नमो नमः। वदन्तु। नमो नमः। अथवा नमस्कारः। वदन्तु। नमस्कारः। अथवा नमस्ते। नमस्ते। समीचीनम्। प्रातः किं वदन्ति? सुप्रभातम्। सायङ्काले रात्रौ किं वदन्ति? शुभरात्रिः। अन्यस्मिन् समये किं वदन्ति? नमो नमः। नमस्ते। क्षम्यताम्। शक्नुम्। हरि ओम्। आम् अहं वेङ्कटरमणः। हा, कुशलं कुशलम्। अस्तु, सायङ्काले आगच्छामि। पञ्च पञ्चवादने आगच्छामि। अस्तु, धन्यवादः धन्यवादः। अस्तु, पश्यन्तु, यदा दूरवाणी आगच्छति तदा किं वदन्ति? हलो। हलो, हलो स्थाने हरि ओम् इति वदामः। किं वदामः?
हरिः ओम्। पुनः वदन्तु हरिः ओम्। एवं कृत्वा वदन्तु हरिः ओम्। हा समीचीनं। अत्र दण्डः अस्ति, चमसः अस्ति, दन्तकूर्चः अस्ति, दूरवाणी अस्ति, करवस्त्रम् अस्ति, पुस्तकम् अस्ति। पश्यतु, दण्डः, अहं दण्डं स्वीकरोमि। चमसः, अहं चमसं स्वीकरोमि। दन्तकूर्चं स्वीकरोमि। सिक्तवर्तिका, सिक्तवर्तिकां स्वीकरोमि। अंकनी, अंकनीं स्वीकरोमि। लेखनी, अहं लेखनीं स्वीकरोमि। दूरवाणी, अहं दूरवाणीं स्वीकरोमि। करवस्त्रं स्वीकरोमि। पुस्तकं स्वीकरोमि। इदानीं अहं पुस्तकं स्थापयामि, करवस्त्रं स्थापयामि, दूरवाणीं स्थापयामि, लेखनीं स्थापयामि, अंकनीं स्थापयामि, दण्डं स्थापयामि, दन्तकूर्चं स्थापयामि, चमसं स्थापयामि, अहं पुस्तकं ददामि, दण्डं ददामि, दण्डं ददामि, दूरवाणीं न ददामि, दूरवाणीं न ददामि, सिक्तवर्तिकां ददामि, दन्तकूर्चं, दन्तकूर्चं ददामि, लेखनीं ददामि, अहं चमसं ददामि, स्वीकरोतु, अंकनीं ददामि, अंकनीं ददामि। भवान् किं ददाति? पुस्तकं ददामि। भवती किं ददाति? भवान् किं ददाति? समीचीनं। भवती किं ददाति? अहं दन्तकूर्चं ददामि। उत्तमं। भवान् किं ददाति? अहं दण्डं ददामि। समीचीनं। किं ददाति भवती? अहं सिक्तवर्तिकां ददामि। समीचीनं। भवती किं ददाति? अहं लेखनीं ददामि। अस्तु, समीचीनं। धन्यवादः। भवतः नाम किम्? मम नाम सुशीलेन्द्रः। अहं सुशीलेन्द्रं पृच्छामि। सुशीलेन्द्रं। भवत्याः नाम किम्? मम नाम सिन्धु। अहं सिन्धुं पृच्छामि। भवत्याः नाम किम्? मम नाम वेदवती। अहं वेदवतीं पृच्छामि। सुशीलेन्द्रः सुशीलेन्द्रं, सिन्धुः सिन्धुं, वेदवती वेदवती। उत्तमम्। इदानीम् अहम् एतत् दर्शयामि, अभ्यासं कुर्मः। राधेश्यामः, रामानन्दम्, शिक्षकम्, आपणिकम्, वित्तकोशम्, नायकम्, विद्यालयम्, मन्दिरम्, पुस्तकम्, नगरम्, मालिका, स्थालिका, सुशीला, कूपी, अंगुली, घटी, लेखनी। उत्तमम्। समीचीनम्। भगवद्गीता, परित्राणाय साधूनां, विनाशाय च दुष्कृतां,
धर्म संस्थापनार्थाय संभवामि युगे युगे। अहम् भगवद्गीतां पठामि। अहम् भगवद्गीतां पठामि। भवन्तः किं किं पठन्ति वदन्तु। अहम् वार्तापत्रिकां पठामि। उत्तमम्। अहम् रामायणं पठामि। समीचीनम्। अहम् काव्यं पठामि। उत्तमम्। अहम् महाभारतं पठामि। उत्तमम्। अहम् वेदान्तं पठामि। समीचीनम्। अहम् सुन्दरकाण्डं पठामि। उत्तमम्। अहम् सुभाषितं पठामि। अहम् विद्यालयं गच्छामि। विद्यालयः विद्यालयम्। अहम् विद्यालयं गच्छामि। भवन्तः कुत्र कुत्र गच्छन्ति वदन्तु। अहम् मुम्बई नगरं गच्छामि। समीचीनम्। अहम् बिहारं गच्छामि। उत्तमम्। अहम् तिरुपतिं गच्छामि। समीचीनम्। अहम् अरण्यं गच्छामि। अरण्यं गच्छति। हा। अहम् मन्दिरं गच्छामि। समीचीनम्। उत्तमम्। इदानीं वयम् एकम् अभ्यासं कुर्मः। माधवः ग्रामः गच्छति। माधवः ग्रामं गच्छति। माधवः ग्रामं गच्छति। वाक्यं वदन्तु। माधवः ग्रामं गच्छति। माधवः विद्यालयं गच्छति। माधवः मथुरां गच्छति। माधवः वाटिकां गच्छति। माधवः दिल्लीं गच्छति। माधवः पुरीं गच्छति। समीचीनम्। इदानीं भवन्तः वाक्यं वदन्तु। कः कः कुत्र गच्छति इति गतं वा भवती वदतु। पवित्र चलनचित्रमन्दिरं गच्छति। समीचीनम्। दीपिका इन्द्रलोकं गच्छति। समीचीनम्। शिलेन्द्रः पातालं गच्छति। एवम्। इदानीं पुनः अभ्यासं कुर्मः। बालकः आपणः गच्छति। पश्यन्तु। बालकः आपणं गच्छति। परन्तु समीचीनम्। अहम् एकां कथां कथयामि, शृण्वन्तु। चन्द्रगुप्तः इति एकः महाराजः आसीत्। सः महाराजः मगधदेशं पालयति स्म। मगधदेशस्य राजा आसीत्। तस्य अमात्यः, चन्द्रगुप्तस्य अमात्यः चाणक्यः इति। सः बहु बुद्धिमान्, निःस्पृहः च आसीत्। आशा नास्ति तस्य। यद्यपि सः महाराजस्य अमात्यः, तथापि सः सरलजीवनं यापयति स्म। सामान्यजीवनं, सरलजीवनं यापयति स्म। एकदा चन्द्रगुप्तः चाणक्यम् आह्वयति प्रजाभ्यः दातुं कम्बलान् यच्छति, प्रजाभ्यः वितरणं करोतु इति। सः चाणक्यः तस्य गृहं नयति, कम्बलान् तस्य गृहं नयति। वस्तुतः चाणक्यः महा अमात्यः, तथापि सः सामान्यकुटीरे वासं करोति। सः कम्बलान् तस्य कुटीरं नयति। चाणक्यः गृहं नीत्वा अत्र राशिं कृतवान्। कम्बलानां राशिः अस्ति अत्र। शैत्यकालः आसीत्, सः
शयनं कृतवान्। बहु शैत्यं सः कंपते स्म, तथापि सः कम्बलं विना शयनं कृतवान्। एकः चोरः, एषः महाधनिकः अस्ति, यथा महाराजस्य अमात्यः, अस्य गृहे बहूनि धनानि सन्ति, चोरयामः इति मित्रेण सह आगतवान्। आगत्य पश्यति चाणक्यः निद्रां करोति, शैत्यकालः बहु शैत्यमस्ति, कंपते, तथापि सः पार्श्वे पश्यति कम्बलानां राशिः अस्ति, तथापि सः न धृतवान्। एतयोः बहु आश्चर्यम् अभवत्, कम्बलानां राशिः अस्ति, चाणक्यः तथैव सुप्तवान्, पत्नी अपि तथैव सुप्तवती इति तस्य आश्चर्यम् अभवत् चोरस्य। अनन्तरं सः चोरः अन्तः गत्वा चाणक्यम् उत्थापयति। चाणक्यः उत्थाय उपविशति, भोः किमर्थम् आगतवन्तः इति पृच्छति। अनन्तरं चोरः पृच्छति, भोः महाशय, अत्र कम्बलानां राशिः अस्ति, तथापि न धृतवान् किल, शैत्यकालः शैत्यमस्ति, किमर्थम् एवं कृतवान्, किमर्थं न धृतवान् इति सः चोरः कुतूहलेन पृच्छति। तदा चाणक्यः एवं वदति, तदा चाणक्यः वदति, भोः कम्बलानां राशिः अस्ति, राजा मदर्थं न दत्तवान्, कम्बलान् मदर्थं न दत्तवान्, प्रजाभ्यः वितरणं कर्तुं दत्तवान्, अतः अहम् एतान् कम्बलान् न धरामि इति सः वदति। चोरस्य आश्चर्यं भवति, किमर्थम् एवमस्ति इति। तदा चोरः वदति, तदा चोरः चाणक्यं पृच्छति, महाशय, भवान् कीदृशः, कीदृशः दयालुः अथवा निःस्पृहः अस्ति, वयम् इतः परं चौर्यकार्यं न कुर्मः, अतः भवतः सकाशात् वयं शिक्षितवन्तः, अतः इतः परं वयं चौर्यकार्यं न कुर्मः इति ते चौर्यकार्यं त्यक्त्वा सज्जनाः भवन्ति। तदा चोरः वदति, भोः भवतः निष्पृहतां दृष्ट्वा अस्माकं लज्जा भवति, वयम् इतः परं चौर्यकार्यं न कुर्मः इति क्षमां याचन्ति। कथायाः अर्थः ज्ञातः वा? अहो, चाणक्यस्य निःस्पृहता। अस्तु, धन्यवादः, नमो नमः।